शमायुष्यमारोग्यमायथा शोभामानं मय्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः यो वैतां ब्रह्मणो वेद अमृतेन उदरां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुर्कीर्तिं प्रजां ददुः भागदेनैवैनं प्रणयति ब्राह्मणार्षे उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिदेवैनं देवताभिरुद्धरति यावदेवै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्यान्नास्मिनं कीर्तयेदेधा एव देवता प्रीणाति पर्याप्यानन्तरायाय सर्वस्तोमोदिरात्रौ उत्तमः सर्वस्याप्यै सर्वस्यविच्यै सर्वमेव तेनाप्नोति सर्वं जयति पश्यति पुत्रं पश्यति पौत्रं प्रजया पशुभिर्मिथुने जायते यस्यैवं विदुषोऽग्निहोत्रं जुह्वति यौजेन एवं वेद शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति लक्ष्मी नारसिंह परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु आरोग्य सिद्धिरस्तु मनोभीष्ट फल सिद्धिरस्तु।